श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। निषुसीदगणपते गणेषु त्वामाहुर्विप्रतमम् कवीनाम्। न त्वत्क्रियते किञ्चनारे महामर्कम् माघवम् चित्रमर्च। ॐ श्रीमहागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामविद्यावतु। ॐ श्रीमहासरस्वत्यै नमः। वेदवातस्य वर्तनिमुरोर्विश्वस्य बृहतः वेदाये अध्यासते। ॐ श्रीवेदपुरुषाय नमः। शतधारमुत्समक्षीयमाणम् विपश्चितम् पितरम् वक्त्वानाम् मेलिम् मदन्तम् पित्रोरुपस्थेतम् रोदसी बिभृतम् सत्यवाचम्। ऋचो अक्षरे परमे व्योमन्यस्मिन् एव अधिविश्वे निषेदुः। यस्तन्न वेद किमृचाकारिष्यति ययित्तद्विदुस्त इमे समासते। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। स्वादिष्ठयामदिष्ठया पवस्व सोमधारया इन्द्राय पातावे सुतः। रक्षोहा विश्वदर्हणिरभयो निमयो हतम् द्रुणासधस्थमासादत्। परिबोधातामो भवमम्भृष्ठो वृत्रहन्तामः परशिराधो मुघोणाम् अभ्यर्षमहाणाम् देवानाम् भीतिमन्धसा अभिवाजमुतश्रवाः। त्वामच्छाः चरामसि तदिदर्थम् दिवे दिवे इन्दोत्वेन आशसाः। पुनातीते परश्रुतम् सोमम् सूर्यस्य दुहिता वारेण शश्वतातना। तमीमन्वीः समर्य आगृह्णन्ति योषणो दश सुसारः पार्ये दिवि। तमीम् हिन्वन्त्यग्रबोधमन्दिवाकुरम् धृतिम् त्रिधातो वारणम् मधु भीममभ्या उत श्रीणन्ति धेन पश्यिषुम् सोममिन्द्राय पातावे। अस्येदिन्द्रो मघेष्वा विश्वाः वृत्राणि जिघ्नते शूरोः मघा च मंहते। पवस्वदेव वीरति पवित्रम् सोमरम् ह्याः इन्द्रामिन्द्रो वृषावीश। आवर्चस्वमहिप्सरो वृषेन्दोद्युम्नवत्तमः आयोनिन्धर्णसिः सदः। अधुक्षतप्रियम् मधुधाराः सुतस्य मेधसाः अपोवासुष्टसुक्रतोः। महान्तम् त्वामहीरण्वापो अर्षन्ति सिन्धवः यद्गोभिर्वासयिष्यसे। समुद्रो हंसुमामृजे विष्टम्भो धरुणो दिवः सोमः पवित्रे अस्मयुः। अचिक्रददृशा हरिर्महान् मित्रो न दर्शतः संसूर्येण रोचते। गिरस्त इन्दवोजसामनुमृज्यन्ते अपस्युवाः। लाभर्मदाय शुम्भासे तन्तामदाय दृश्वाय उलोककृत्वमीमहे तव प्रशस्तयो महीः। अस्मभ्यामिन्दरिन्द्रयुर्मध्वः पवस्वधाराया पर्जन्याः वृष्टिमा इव। गोषादिन्द्रो नृषाश्च श्वसा वाजसा उत आत्मा यज्ञस्य पूर्व्यः। एष देवो अमर्त्यः पर्णवीरीव धीयति अभिद्रोणान्यासदम्। एष देवो विपाकुतो तिक्परांसि धावति पवमानो अदाभ्यः। एष देवोऽपि पञ्चभिः पवमानरतायुभिः हरिर्भाजाय मृज्यते। एष विश्वानिवार्या शूरो यन्नीव सत्ताभिः पवमानस्य शासति। एष देवो रासर्यति पवमानो दशस्यति आविष्कृणोति भग्वणुम्। एष विप्रैरभृष्टो दोषो देवो विगाहते। दधद्रत्नानि दाशुषे। एष दिवम् विधारति तिरो रजांसि धाराया पवमानः कणिक्रदते। एष दिवम् व्यासारत्तिरो रजांस्यस्पृतः पवमानः स्वध्वरः। एष प्रत्नेन जन्मना देवो देवेभ्यः सुतः हरिः पवित्रेः अर्षति। एष उस्यवोरव्रतो जज्ञानो जनयन्विषाः धाराया पवते सुतः। सनाः च सोमजेषी च पवमानमहिश्रवाः अथा नोपस्य संस्कृति। स नाज्योतिः स नास्वा अर्विश्वाः च सोमसौभागा अथा नोपस्य संस्कृति। स नादक्षामुदक्रतुमप सोममृधो जहि अथा नोपस्य संस्कृति। अवीतारः पुनीतन सोममिन्द्राय पातावे अथा नोपस्य संस्कृति। त्वम् सूर्येणाभाजतः क्रत्वातवोतिभिः अथा नोपस्य संस्कृति। तः क्रत्वातवोतिभज्योक्पश्येम सूर्यम् अथा नोपस्य संस्कृति। अभ्याः स्वायुध सोमद्विपरः संवयम् अथा नोपस्य संस्कृति। अभ्या अर्षाणापच्योरयम् समत्सु सासैः अथा नोपस्य संस्कृति। मायज्ञेरावीवृधन् पवमानविधर्मणि अथा नोपस्य संस्कृति। रयन्नश्चित्रमश्विनमिन्दो विश्वायुमाभार अथा नोपस्य संस्कृति। समिद्धो विश्वनस्पतिः पवमानो विराजति प्रीणन् वृषा कणिक्रदत्। तनो न पात्पवमानः शृङ्गे शिशानो अर्षति अन्तरिक्षेण राराजते। ईळेन्यः पवमानो रहिर्विराजति मधोर्धाराभिरोजसा बर्हिः प्राचीनमोजसा पवमानस्तृणन् हरिः देवेषु देव ईरे। उदातैर्जहते बृहद्वारो देवीर्हिरण्ययीः पवमानेन सुष्टुताः। सुशिल्पे बृहती मही पवमानो भृण्यति न क्रोषा सा न दर्शते। उभा देवान् चक्षसा होताः राधीव्याः हुवे पवमान इन्द्रो वृषा भारती पवमानस्य सरस्वतीळामही। इमन्नो यज्ञमागामन्तिस्रो देवीः सुपेशसः त्वष्टारमग्रजाम् गोपाम् पुरोया।